नंदीश्वर गोत्रोद्भवस्य इदमानस्य नामधेयस्य चन्द्रशेखरनामधेयस्य सुमित्रानामधेयस्य समीश्वरनामधेयस्य धनुकमहीनामधेयस्य मौलस्यनामधेयस्य आर्यष्टमनामधेयस्य भागकुटुम्बस्य गोत्रोद्भवस्य कामगोत्रोद्भवस्य जमानस्य नामधेयस्य श्रावणनामधेयस्य नागराजनामधेयस्य महेश्वरनामधेयस्य मल्लिकार्जुनामधेयस्य भागकुटुम्बस्य काणिगोत्रोद्भवस्य काशैकानामधेयस्य गौरम्भानामधेयस्य काशमहानामधेयस्य कल्याणीनामधेयस्य रविकार्तिकनामधेयस्य शिवशेखरनामधेयस्य सहकुटुम्बस्य बन्धनगोत्रोद्भवस्य रमेशनामधेयस्य पुष्पाञ्जलिनामधेयस्य भार्गवनामधेयस्य प्रभासनामधेयस्य ओम पंचहस्ताय नमः ओम पार्वतीनंदनाय नमः ओम प्रभवे नमः ओम कुमारधरे नमः ओम अक्षोभ्याय नमः ओम कुंभरासभंजनाय नमः ओम प्रमोदाय नमः ओम मोदकप्रियाय नमः ओम कांतिमते नमः ओम भूमते नमः ओम कामिने नमः ओम कपिकमलप्रियाय नमः ओम ब्रह्मचारिणे गोत्रोद्भवस्य श्रीवेंकटनामधेयस्य लक्ष्मीदेवीनामधेयस्य श्रीनिवासनामधेयस्य कवितानामधेयस्य नीनामवस्त्रवस्त्रहं जयेश्वराब्धं ब्रह्मणां ब्रह्मणस्पदान् संवन्नोदपित्रे तथाधनं विमहाघनाधिपतये नमः नमस्कारं नमो प्रातपदये नमो घनपदये नमः प्रणवपदये नमस्ते अस्तुलम्भोदराय एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः అందరూ కూడా పైకి వచ్చి మనసులో ఓం నమ గణపతయే నమః అనుకుంటూ ఆ ఒక కమలపాటి స్వామిగా వేస్తే తీసుకోండి ओम विघ्नेश्वराय नमः ओम विनायकाय नमः ओम दैमागोराय नमः ओम भिमुखाय नमः ओम प्रमुखाय नमः ओम भिमुखाय नमः ओम बुद्धे नमः ओम सुप्रदीपाय नमः ओम सुगंधये नमः ओम पुरादक्षाय नमः ओम प्रगणाय नमः ओम प्राज्ञाय नमः ओम विश्वगुणाय नमः ओम विश्वनेत्रे नमः ओम विराटपदये नमः ओम श्रीपदये नमः ओम वासुपदये नमः ओम शंकारिणे नमः ओम आश्रितवत्सलाय नमः ओम शिवप्रियाय नमः ओम श्रीजयकारिणे नमः ओम शाश्वताय नमः ओम बलायुधाय नमः ओम बलात्मजाय नमः ओम पुराणपुरुषाय नमः ओम प्रोष्ठे नमः ओम शाश्वताय नमः ओम बलायुधाय नमः ओम बलात्मजाय नमः ओम पुराणपुरुषाय नमः ओम प्रोष्ठे नमः नमः ओम कुंभरासरबंधनाय नमः ओम प्रमोदाय नमः ओम मोदकप्रियाय नमः ओम कांतिमते नमः ओम मोदकप्रियाय नमः ओम कांतिमते नमः ओम विभुमते नमः ओम कामिने नमः ओम कपिष्टफलप्रियकारकाय नमः ओम धियसे नमः यद्गंधूरनिलयाय नमः ओम पटवे नमः ओम अदुष्टभाभागिने नमः ओम ज्योतिषे नमः ओम भक्तनिलये नमः ओम भावगम्याय नमः नायकाय नमः ओम भैमाधुराय नमः ओम भिमुखाय नमः ओम दिव्यदशमाग्रहयामि धूपदीपारिन्दरे शुद्ध आचमनीयानि समर्पयामि అందరూ కూడా మీకు కొబ్బరికాయ తీసుకొని నమస్కారం చేసుకొని కొట్టి ఇక్కడ తీసుకొచ్చేటండి కొబ్బరికాయ తీసుకోండి కొబ్బరికాయ తీసుకోవాలి
विनायक स्वामी देवताभ्यो नमो नमः। जय बोलो गणेश महाराज की जय। बोलो गणेश महाराज की जय। बोलो गणेश महाराज की जय। श्रवणाय गुरुमहे कामेश्वरो वै श्रवणो दधात श्रीवरदमूर्तये नमो नमः। प्रकृष्टः पापनाशाय प्रकृष्टः बलसिद्धये प्रदक्षिणोडीशा प्रसीद घननायक प्रसीद घननायक प्रसीद घननायक देवरसिद्धनायक स्वामिदेवताभ्यो नमः। तम पादालयोः सुवर्णभेदोत्तभूम्यं मन्त्रपुष्पाकृतैः प्रदक्षिणनमस्कारान् समर्पयामि। जय भगवन्तेश्वर भगवान् की जय। गणपति बप्पा मोरया। विश्वेश्वरनामयस्य चंद्रशेखरनामयस्य मोरेश्वरनामयस्य श्रीजनामयस्य भगवद्भवाय श्रीमोदस्य नामयस्य अशोकनामयस्य योगिनामयस्य भगवद्भवाय भगवद्भवाय शिवदत्तस्य लिंगनामयस्य चंद्रनामयस्य लक्ष्मीनामयस्य अक्षयकुमारस्य सहकुटुम्बस्य भगवद्भवायां अनुपुराणामयस्य अनुपुर यूट्यूब चैनल श्रीजनारुद्रस्य भगवद्भवास्य जयभद्रस्य शिवानामयस्य नागेश्वरामयस्य सुनीलामयस्य कृष्णवेणीनामयस्य सहकुटुम्बस्य भगवद्भवाय अमलेश्वरनामयस्य नागराजनामयस्य शिवनामयस्य नागलक्ष्मीनामयस्य श्रावणीनामयस्य वरुणदेवनामयस्य नागसाहितीनामयस्य सहकुटुम्बस्य सुमित्रभद्रस्य गिरिनामयस्य श्रीनामयस्य सुरलिकानामयस्य दीर्घनामयस्य सहकुटुम्बस्य गोपुरनामयस्य नरसिंहनामयस्य ललितानामयस्य गोपादेवीनामयस्य संतोषनामयस्य साईनामयस्य सहकुटुम्बस्य वैवाहभद्रस्य मलफलभद्रस्य भवनमहानामयस्य श्रीरामनामयस्य माधवीनामयस्य नागराजनामयस्य लक्ष्मीनामयस्य गोपिकानामयस्य भूपालनामयस्य सहकुटुम्बस्य भिन्ननामयस्य वरलक्ष्मीनामयस्य वरशेखरनामयस्य देवतानामयस्य लोकीनामयस्य भरतवर्धनामयस्य महेश्वरनामयस्य गोत्रस्य पशुरगोत्रस्य रंगनायकनामयस्य रणमहानामयस्य साईनामयस्य भावनानामयस्य सहकुटुम्बस्य ओम गणपतये नमो नमः। ओम गणपतये नमः। ओम तुम्बुकाय नमः। ओम एकदंताय नमः। ओम कपिलाय नमः। ओम गजकर्णिकाय नमः। ओम लंबोदराय नमः। ओम विकटाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। ओम वैमाभुराय नमः। ओम शिवकाय नमः। ओम ब्रह्मकाय नमः। ओम शिवकाय नमः। ओम भुजाय नमः। ओम सुप्रदीपाय नमः। ओम सुराष्टाय नमः। ओम सुरारित्रे नमः। ओम महागणपति नमः। महंगे नमः। महाकालाय नमः। महाकालाय नमः। हेम भय नमः। नमः
स्वग्रीवाय नमः महोदयाय नमः महोत्कटाय नमः महावीराय नमः मंत्रे नमः ओम मंगलस्वरूपाय नमः ओम धर्माय नमः पराभ्याय नमः ओम प्रकृति नमः विष्णुकाय नमः ओम श्रीमुखाय नमः ओम प्रमुखाय नमः ओम श्रीमुखाय नमः ओम हृदय नमः ओम सुप्रदीपाय नमः ओम सुरारिकाय नमः ओम सुरारिज्ञाय नमः ओम महागणपते नमः महंगाय नमः महाकालाय नमः महाकालाय नमः देवमुखाय नमः नमृताय नमः स्वग्रीवाय नमः महोदयाय नमः महोत्कटाय नमः महावीराय नमः मंत्रे नमः ओम मंगल ओम नमो गणपतये नमो गणपतये नमः प्रभवतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशने शिवदूताय स्तुवरदमूर्तये नमो नमः वैष्णवस्करं यस्कुनमः श्री वरदक्षिणाय भगवान् देवताभ्यो नमः ओम చిన్న ఒకరు చేయండి వినాయక స్వామి దేవతాభ్యో నమః నమస్కారం जय बोलो विघ्नेश्वर जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की आरत इसका कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वतः అంటే మేము ఈ కార్యక్రమం తలపెట్టినా ఏ పని చేసినా ఇటువంటి కార్యక్రమం తలపెట్టుకుని ఇటువంటి ఆటంకాలు లేకుండా ఇటువంటి గొడవ లేకుండా ఇటువంటి మనస్పర్ధలు లేకుండా అన్ని బాగుండాలని చెప్పేసి మనసులో 3 మార్లు ఓం స్వామి గణపతయే నమో నమః అనుకొని అనండి బయటికి ఓం గణపతయే నమో నమః పాదాలయో సువర్ణ వేదోత్తర దివ్య మంత్ర పుష్పాంజలి సమర్పయామి అక్కడ వేసేసేయండి అందరూ కూడా ఓం నమః శివాయ ఫ్రూట్స్ ఆపిల్స్ తెచ్చాడు కదా అదే కదా నాకు కూడా 4 గంటలు కావాలి రానా పెట్టు